गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नहि पूर्ववाक्यं श्रवणादिक्रियाश्च स्वस्वविषयेष्वेव भवन्ति। श्रवणादिक्रियाः स्वस्वविषयेषु इत्युक्ते शब्दादिविषयेषु एव, न तु शब्दादिविषयान् विहाय श्रवणादिक्रिया आत्मनि न भवति। न हि मन्तव्यादन्यत्र मन्तुर्मननक्रिया सम्भवति। तथैव मन्तुः मननक्रिया अपि मन्तव्यादन्यत्र न भवति। मंतव्यम् इत्युक्ते मंतव्यविषय, मननविषय मंतव्य। मननविषयात् अन्यत्र कुत्र? आत्मनि। मननविषयादन्यत्र इत्युक्ते विषये मननं मंतव्यमेव मनुते, मंतव्यमेव मनुते, न तु मंतारं मनुते। पूर्वपक्षी किमवोचत्? श्रोता द्रष्टव्यः, मंता द्रष्टव्यः। मंता कथं श्रोतारं मंतारं कथं ज्ञातुं शक्नोति? अंतःकरण क्रियया श्रोतुः मंतुः क्रियया, श्रवणादिक्रियया तत्तद् विषयान् इत्युक्ते ज्ञेयान् एव विषयीकरोति, ज्ञातारं विषयी न करोति, ज्ञातारं न विषयीकरोति। विषयी न करोति इति न वक्तव्यं, विषयीकरोति इति एकः शब्दः, न विषयीकरोति इत्येवं वक्तव्यम्। अत एव ज्ञाता ज्ञेयमेव जानाति, न तु ज्ञातारं विषयीकर्तुं शक्नोति इत्युक्तम्। ಈಗ आगामी भाष्यभागे पूर्वपक्षी ब्रूते ननु मनसा सर्वमेव मंतव्यं। मनसः सर्वमपि मननविषयो भवति। मननं श्रवणम् इत्यादिकं यद्यदस्ति, मननम् इत्युक्ते श्रवणं मननम् इत्यादिकं यद्यद् मनसा क्रियते तत् सर्वमपि मनसः विषयं भवति खलु इति पूर्वपक्षी ब्रूते। पूर्वपक्षिणः अभिप्रायेण सर्वमपि मनसो विषयः, मनसः अविषयः नास्त्येव। अत्र अथवा स एव शब्दान्तरैः एवं वक्तुं शक्यते। ನಿಮಗೆ ಕೇಳಿಸ್ತಾ ಇದೆಯಾ? ಒಂದು ನಿಮಿಷ, ಇದು ರಿಸೌಂಡ್ ಬರ್ತಾ ಇದೆ. सर्वमपि प्रत्ययविषयः एव। पश्य, पूर्वपक्षी न केवलं पूर्वपक्षी इत्युक्ते सामान्यजनाः लौकिकाः सर्वे अपि ये शास्त्राणि स्वयं पठितुमिच्छन्ति ते किं मन्यन्ते? सर्वमपि स्वमनसः विषयो भवेदिति। कथं पठन्ति? चक्षुषा पठन्ति, पश्यन्ति, मुखेन पठन्ति, श्रोत्रेण शृण्वन्ति। एतत् सर्वं तु मनसः प्रत्ययः एव भवति। आत्मा, ब्रह्म, माया, जगत्, सृष्टि, प्रकृति, एतत् सर्वं कथम् अवगन्तुं प्रयतन्ते? एते मनसैव। ते मन्यन्ते मनसः साहाय्येनैव, मनसा एव द्रष्टुमिच्छन्ति, अवगन्तुं प्रयतन्ते। तेन इदं अयं निश्चयो भवति, सर्वमपि मनसा एव अवगन्तुम् इच्छन्ति इति।
मनसा एव अवगन्तुम् इच्छन्ति. सी इदं वाक्यं समस्तलौकिकजनानां वाक्यमिदं, न केवलं नैयायिकानाम्. एवं शङ्करभाष्यम् आधुनिकजीवनाय संयोजयेत्, तदा स्पष्टम् अवगन्तुं शक्यते. नो चेत् शङ्करभाष्यं प्राचीनविषयाणामेव अस्ति इति. आधुनिकविषयाणामप्यस्ति. अत्र पश्य, ननु मनसा सर्वमेव मन्तव्यं. सैन्स् विज्ञानं वा, सैकालजि वा, आधुनिकफिलासफि वा, पाश्चात्यफिलासफि वा, पाश्चात्यदर्शनं वा, भारतदर्शनं वा, अथवा अर्थशास्त्रं, राजनीतिशास्त्रम्, अथवा यत्किमपि शास्त्रं भवेत्, सर्वाणि शास्त्राणि तत्तत् शास्त्रकाराः कथम् अवगन्तुम् इच्छन्ति, कथम् अवगन्तुं प्रयतन्ते? मनसैव. सर्वमपि मनसा अवगच्छामः. मनसः विषयो सर्वोऽपि भवति. यो मनसः विषयो न भवति तन्नास्त्येव. एवं मन्यन्ते खलु. यो मनसः विषयो न भवति सन्नास्त्येव. ननु मनसा सर्वमेव मन्तव्यं. सर्वं जगति यद्यदस्ति, यानि यानि शास्त्राणि सन्ति, तत्तत् शास्त्रविषयाः, तेषां सर्वेषां शास्त्राणां विषयाः मनसा एव अवगन्तव्या. मनः इत्युक्ते वृत्ति, अन्तःकरणवृत्ति. अन्तःकरणवृत्त्या एव सर्वोऽपि अवगन्तव्यः. अन्तःकरणवृत्तेरविषयो नाम नास्त्येव इति पूर्वपक्षी मन्यते. तस्य प्रतिवचनं सिद्धान्तिना उच्यते सत्यमेवं. सत्यमिति वस्तुतः सत्यं न, सत्यमेवमिति अङ्गीकृत्य तत्र दोषं प्रदर्शयति. सत्यमित्युक्ते भवता उक्तं सामान्यतया सत्यम्, एकस्मिन् पक्षे सत्यं, न तु पूर्णसत्यं, किन्तु इन् ए वे इट् इस् ट्रू इति. सत्यम् इति यदा भाष्यकारः ब्रूते अत्र इन् ए वे इट् इस् ट्रू इति, अत्र पूर्णतया न अङ्गीकरोति. सत्यमेवम्, एवं सर्वमपि मनसैव ज्ञातव्यं. सर्वोऽपि विषयः मनसः विषयः एव भवति इति यदुच्यते तत्तु सत्यमेव. सत्यमेव इत्युक्ते सामान्यतया सत्यं. सामान्यतया इत्युक्ते इन् ए जनरल् वे. तथापि इति ततः भेदं ब्रूते. डिफर्स्. आदौ अङ्गीकृत्य नेक्स्ट् डिफर्स्. आदौ अङ्गीकृत्य तथापि यट् इति तथापि इत्यनेन किञ्चित् विशेषं ब्रूते, तस्य अनङ्गीकारमपि ब्रूते. आदौ अङ्गीकृत्य केनचित् अंशेन अनङ्गीकारं वक्तुमिच्छति. तथापि सर्वमपि मन्तव्यं, मन्तारमन्तरेण मन्तुं न शक्यम्. अस्तु, सर्वमपि मन्तव्यं, मनसा एव मन्तुं शक्यते. अस्तु नाम सर्वमपि मनसा मन्तव्यं, कस्य मन्तव्यं भवति? कश्चन मन्ता भवेत्. मन्ता इत्युक्ते ज्ञाता. सर्वमपि ज्ञातव्यं, मनसा एव ज्ञातव्यम्. अस्तु नाम तावन्मात्रम् अङ्गीक्रियते, किन्तु तद् ज्ञातव्यं मनः एव जानाति, अथवा मनः परिकरं कृत्वा, मनः परिकरं कृत्वा कश्चन ज्ञाता भवेत्. मनसो अतिरिक्तः ज्ञाता मनसः माध्यमेन सर्वं जानाति, अथवा मनः एव सर्वं जानाति मन्तुर्विनैव. ज्ञातुर्विनैव मनः एव जानाति किम्? ज्ञातुर्विना. अत्र यदेव सर्वमपि मन्तव्यम् इति वाक्यमस्ति, भाष्यवाक्यं. तत्र अहं किञ्चित् परिवर्त्य वदामि. तथापि यदेव सर्वमपि मन्तव्यम् ಅಂದರೆ सर्वमित्युक्ते यद्यत् सर्वम् इति. सर्वमपि मन्तव्यं, सर्वमपि ज्ञातव्यं. सर्वमपि मन्तव्यम् अथवा सर्वमपि ज्ञातव्यं. यद्यत् सर्वमपि ज्ञातव्यं तत्तत् मन्तारमन्तरेण न मन्तुं शक्यं. यद्यत् तत्तत् इति मया योजितं, तत्र नास्ति. स्पष्टीकरणाय यद्यत् सर्वमपि
यद्यत् सर्वमपि मंतव्यं, मंतव्यम् इत्युक्ते ज्ञातव्यं, यद्यत् सर्वमपि ज्ञातव्यं, यद्यद् ज्ञातव्यम् एवमेव वदामः, तथापि यद्यद् ज्ञातव्यं तत्सर्वमपि, एवं कुर्मः वाक्यं, यद्यद् ज्ञातव्यं तत्सर्वमपि, एवं कृते तत्सर्वमपि मंतारमंतरेण, ज्ञातारमंतरेण, अंतरेण इति विना, ज्ञातारं विना न ज्ञातुं शक्यं। सी ज्ञेयं सर्वं ज्ञानविषयो भवेत्। ज्ञानमित्युक्ते प्रत्ययः। यद्यद् ज्ञेयं तत्सर्वं ज्ञानविषयो भवेत्। भवतु नाम तावत् अङ्गीक्रियते। यद्यद् ज्ञातव्यमस्ति तत्सर्वं ज्ञानविषयो भवेत्, ज्ञानविषयो भवति। ज्ञानविषय इत्युक्ते प्रत्ययविषयः। अत एव सत्यमेवम् इति पूर्वम् अङ्गीकृतं भाष्यकारैः। ज्ञानविषयं प्रत्ययविषयो भवति, किन्तु मंतारमंतरेण न मंतुं शक्यं। मंता कश्चन भवेत् यो, मंता इत्युक्ते ज्ञाता कश्चन भवेत् यो ज्ञानसाहाय्येन ज्ञेयं जानीयात्, प्रत्ययसाहाय्येन विषयं जानीयात्, प्रत्ययसाहाय्येन विषयं जानीयात्, तादृशः ज्ञाता कश्चन भवेत्। ज्ञातारं विना कथं ज्ञातुं शक्यते? किन्तु पूर्वपक्षे एतावत्पर्यन्तं ज्ञाता अपि ज्ञेयवत् ज्ञानविषयः मन्यते। ज्ञाता अपि ज्ञेयवत् ज्ञानविषयं मन्यते पूर्वपक्षे। सर्वमपि इति यदा पूर्वपक्षी सर्वमिति ब्रूते, ज्ञाता अपि प्रत्ययविषयो भवति इति। ज्ञाता अपि यदा ज्ञाता अपि प्रत्ययविषयो भवति, स जीवमात्रं भवति। यदा सिद्धान्ती ब्रूते ज्ञाता तु प्रत्ययविषयो न भवति, यदा सिद्धान्ती ब्रूते ज्ञाता तु प्रत्ययविषयो भवति, ज्ञाता एव ज्ञाता सर्वेषां प्रत्ययमूलकं, प्रत्ययमाध्यमेन अथवा प्रत्ययपूर्वकं प्रत्ययमूलकं सर्वस्य ज्ञाता कश्चन भवेत्। ज्ञाता ज्ञाता एव भवेत्, न तु ज्ञेयं ज्ञानविषयो न भवेत्। स एव ज्ञाता। ज्ञाता तु ज्ञाता एव, ज्ञानविषयो न भवति। आधुनिकाः ये सैंटिस्ट् आत्मानं सैंटिस्ट् मन्यन्ते, एवमेव पृच्छन्ति, आत्मा अपि मनसः विषयो भवेदिति। मनसः विषयो न भवति चेत् आत्मा नास्ति। आत्मा कुत्र अस्ति? कान्शियस्नेस् इति। कान्शियस्नेस् कुत्रास्ति? कान्शियस्नेस् कुत्रास्ति, कथमस्ति इति मनसा एव परीक्षा तन्निश्चिनुमः इति। चैतन्यमपि मनसा एव परीक्षा निश्चिनुमः इति एवं प्रयतन्ते। तथैव प्रश्नं कुर्वन्ति, तथैव इच्छन्ति, तथैव मनसा एव ज्ञातुं शक्नुवन्ति, ज्ञातुम् इच्छन्ति। किन्तु ज्ञाता सर्वे मनसा यद्यद् ज्ञातव्यं सर्वज्ञेयविषयाणां ज्ञाता कश्चन भवेत् न वा? ज्ञाता तु सर्वमपि यद्यत् मन्तव्यं तत्तत् सर्वमपि मंतारमंतरेण मंतुं न शक्यम्। ಹಲೋ ಇದು ಅನ್ವಯಂ ಕೆಲವು ಕಡೆ ಮಾಡಬೇಕಾಗ್ತದೆ. ಕದಾಚಿತ್ ವಾಕ್ಯಸ್ಯ ಅನ್ವಯೇ ಕೃತೆ ಸ್ಪಷ್ಟೋ ಭವತಿ. ಅತ ಏವ ಮಯೋಕ್ತಂ ಅನುವಾದೇ ಶ್ರೀಚರಣಾನಾಂ ಅನುವಾದೇ ಬಹವೋ ವಿಷಯಾಃ ಸ್ಪಷ್ಟೀಭೂತಾಃ, किन्तु अनुवादं विहाय केवलं टिप्पणं गृह्यते चेत् कठिनांशानामेव निरूपणं प्रतिपादनं टिप्पणे कृतं। किन्तु अनुवादे अपि
केचन अंशाः सन्ति ते न आयान्ति केवलं संस्कृतं संस्कृतमेव लिख्यते चेत् भाष्यमात्रं लिख्यते चेत् अनुवादसाहाय्येन कतिचन अतिरिक्तटिप्पणानि अपि योजनीयानि इति मम अभिप्रायः। अतिरिक्तटिप्पणानि अनुवादसाहाय्येन करणीयानि। अत्र पश्य तथापि सर्वमेव मन्तव्यं मन्तारमन्तरेण इति स्पष्टं न भवति। एतद् वाक्यम् एवम् अन्वयं कार्यं, तथापि अहम् अन्वयं करोमि। पश्य, तथापि यद्यद् मन्तव्यं तत्तत् सर्वमपि एवं कर्तव्यं। यद्यद् मन्तव्यं तत्तत् सर्वमपि मन्तारमन्तरेण मन्तुं न शक्यम्। एवं कृते वाक्यं स्पष्टीभवति, वाक्यार्थः स्पष्टः भवति। अस्तु, पूर्वपक्षी व्यामूढो जातः, पूर्वपक्षी व्यामूढो अभवत्। पूर्वपक्षिणः यः सिद्धान्तः यः पक्षः आसीत् स पक्षः अनेन निरस्तः। स्वपक्षस्य विरुद्धमत्र पूर्वपक्षी किममन्यत? पूर्वपक्षी किममन्यत? सर्वमपि मनसः प्रत्ययेनैव ज्ञातुं शक्यते। अत्र सिद्धान्तिभूते सर्वमपि ज्ञातुं शक्यते, ज्ञेयमेव सर्वमपि ज्ञातुं शक्यते, किन्तु तत् सर्वं तु ज्ञेयमेव न तु ज्ञाता। सिद्धान्तिब्रूते सत्यं सर्वमपि मनसा ज्ञातुं शक्यते, किन्तु सर्वं किं? सर्वमपि ज्ञेयमेव ज्ञातुं शक्यते, न तु ज्ञाता। सर्वमपि ज्ञेयमेव ज्ञातुं शक्यते, न तु ज्ञाता। ज्ञाता तु ज्ञाता एव भवेत्, ज्ञेयं भवितुं नार्हति, अन्तःकरणविषयो भवितुं नार्हति, ज्ञाता एव भवेत्। अय्यो, एवमुक्ते किं कार्यं? पूर्वपक्षिणः सर्वोऽपि पक्षः निरस्तो अभूत्। पूर्वपक्षिणः मूलसिद्धान्तः एव खण्डितो अभूत्। अतएव पूर्वपक्षी कन्फ्यूस्ड्, व्यामूढः। पूर्वपक्षी व्यामूढो भूत्वा पुनः प्रश्नं करोति, यद्येवं किं स्यात्? एवमित्युक्ते मन्ता ज्ञेयं सर्वं ज्ञातुं शक्यते मनसा, किन्तु ज्ञाता तु मनसा ज्ञातुं न शक्यते। एवं चेत् यदि एवमित्युक्ते यदि ज्ञाता मात्रं ज्ञातुं न शक्यते, ज्ञाता पृथक् तिष्ठति। ज्ञेयसकाशात् स्वतन्त्रः पृथक् तिष्ठति। ज्ञाता एक एव, ज्ञातृमात्रं ज्ञेयो न भवति। एवं चेत् किं स्यात्? किं स्यात् इत्युक्ते किं निश्चयः स्यात्? को निश्चयः स्यात्? किं फलति? किं फलं स्यात्? यदि एवं कृते, यदि सिद्धान्तिनः पक्षे अङ्गीकृते सति किं फलं स्यात्? वाट् विल् बि द रिजल्ट्? किं फलं स्यात्? सिद्धान्ति अधुना ब्रूते, अधुना सिद्धान्ति स्वपक्षम् आनयति। इदमत्र स्यात्। किं स्यात्? सर्वस्य योऽयं मन्ता स मन्तैव इति न स मन्तव्यः स्यात्। पश्य, सर्वस्य मन्ता इत्युक्ते ज्ञाता श्रोता, यदेव वक्तुं शक्यते, श्रोता मंता द्रष्टा ज्ञाता। सर्वस्य मन्तैव भवति इति न स मन्तव्यः स्यात्। सर्वस्य ज्ञाता एव भवति, ज्ञेयं न भवति, ज्ञेयो न भवति। सर्वस्य श्रोता एव भवति, तश्रोतव्यो न स्यात्। सर्वस्य द्रष्टा एव भवति, न तु दृश्यविषयः स्यात्। अनेन ज्ञाता स्वतन्त्रः प्रत्ययविषयो न भवति, ज्ञाता प्रत्ययविषयो न भवति, प्रत्ययात् अविषयः, प्रत्ययस्य अविषयः स्वतन्त्रः साक्षिभूतः इति साक्षिस्वरूपं निश्चेतुमिच्छति अत्र सिद्धान्ति। पूर्वपक्षी एतन्न जानाति। सर्वस्य योऽयं मन्ता सः मन्त इव, केवल मन्ता इत्युक्ते
स मन्तैव इत्युक्ते को अर्थः? केवल मन्ता, केवल ज्ञाता, ज्ञेयो कदाचित् न भवति। ज्ञेयः कदाचित् न भवति, केवल ज्ञाता इत्युक्ते साक्षी एव। साक्षी इत्युक्ते केवल चैतन्यं। केवल चैतन्यं न कस्यचित् विषयो भवति, चैतन्यस्य विषयः अन्यत् सर्वं भवति। अन्यत् सर्वं चैतन्यस्य विषयो भवति, किन्तु चैतन्य आत्मा विषयो न भवति। किन्तु पूर्वपक्षे किममन्यत? साक्षी विषयो भवति, ईश्वरः विषयो भवति इति उपनिषत्पुरुषः विषयो भवति, एवं त्रयः आत्मानः इति। त्रिविध आत्मनः त्रैविध्यं केन प्रमाणेन निश्चितं? कथं निश्चितं? आत्मा त्रिविधः इति। ततः पूर्वपक्षिणः आत्मनः त्रिविधत्वप्रतिपादनात् पूर्वं सिद्धान्तिना उक्तं तत्र सृष्टिप्रक्रिया जीवरूपेण प्रवेशः, एतस्य सर्वस्य तात्पर्यम् आत्मा एक एव इति सिद्धान्तिना उक्तं। पूर्वम् आदौ, सर्वस्य आदौ उक्तम् एतेषां सर्वेषां प्रक्रियाणाम् सर्वासां प्रक्रियाणां तात्पर्यम् आत्मनः एकत्वम्, आत्मा एक एव अस्ति इत्येव तात्पर्यम्। जीवरूपेण प्रवेश इत्युक्ते स एव आत्मा, न तु नूतन आत्मा। तस्य अतिरिक्त आत्मा जीवरूपेण प्रविशति इति नार्थः। जीवो वा ईश्वरो वा आदौ सृष्टिकर्ता वा आत्मा एव एक एव आसीदिति उपनिषत्पुरुषः। आत्मा एक एव आसीत् यदुच्यते स उपनिषत्प्रतिपाद्यः उपनिषत्प्रतिपाद्यो औपनिषदः पुरुषः परमात्मा। स ईक्षता इत्युक्ते ईक्षणपूर्वकं जगत्सृजति स ईश्वरः। पुनः जीवरूपेण प्रविशति यो प्रविष्टः स जीवः। अत्र प्रविष्ट पूर्वपक्षी मन्यते प्रविष्ट आत्मा एकः, ईक्षणपूर्वकं जगत्स्रष्टा द्वितीयः, आत्मा एक एव आसीत् इति यत्युक्तं स प्रथमः, तृतीयः। एवं त्रयो आत्मानः इति ऐतरेय उपनिषदि यो प्रतिपादितः तत्र त्रयः आत्मानः प्रतिपादिताः सन्ति इति पूर्वपक्षी मन्यते। किन्तु सिद्धान्ति ब्रूते किमुक्तम् आदिमवाक्यम्? आत्मा एक एव आसीत् नान्यत् किञ्चन मिषत् इत्युक्तं खलु। आत्मा एक एव आसीत्, आत्मा एक एव आसीत् इति न, किमपि वाक्यमस्ति। आत्मा वा इदमेक एव अग्र आसीत्, आत्मा वा इदमेक अग्र आसीत् इति पूर्वपक्षी मन्यते एकः आत्मा। स ईक्षत इति आरभ्य ईश्वरात्मा, प्रविष्टः इति यदा प्रवेशं गतः तृतीय आत्मा। एवं त्रयो आत्मानः एवं वर्णयितव्यम्। उपनिषदः व्याख्यानम् एवं करोति। लौकिकाः ये स्वयं पाठकाः, उपनिषद् मंत्राणां स्वयं पाठकाः येषु दिनेषु एवं स्वयं पठित्वा एवं अर्थं कुर्वन्ति। संप्रदायो नास्ति, गुरुमुखतः अध्ययनं नास्ति, वैराग्यादि अधिकारित्वं नास्ति, आदौ अधिकारित्वं नास्ति, गुरूपसदनं नास्ति, संप्रदायो नास्ति, मोक्षपुरुषार्थो नास्ति, केवलं कुतूहलात् पठितुमिच्छन्ति। अस्मत् हिन्दुमते किमस्ति इति केवलं कुतूहलात् औत्सुक्यात् पठितुमिच्छन्ति, उत्सुकतया पठितुमिच्छन्ति। केवलं कुतूहलात् पठन्ति चेत् किम् आत्मा ज्ञातुं शक्यते? अद्वितीय आत्मा। अत्र नैयायिकानां पक्षः संप्रदायरहितत्वात् अग्रे वक्षति, भाष्यकारः एव वक्षति। नैयायिकाः अथवा काणादाः एवम् उपनिषदाम् अर्थम् एवं किमर्थम् अकुर्वन्? उपनिषदर्थं तत्र पश्य 71 भाष्यभागः, 71 भाष्यभागं पश्य, अग्रे पश्य। बाह्य अनित्य दृष्ट्युपादिवशात्तु लोकस्य, लोकस्य इत्युक्ते सामान्यजनानां
बाह्य अनित्यदृष्टिरेव अस्ति, नित्यदृष्टि पारमार्थिकदृष्टिर्नास्ति, व्यावहारिकदृष्टिरेव अस्ति। तार्किकाणां च, तार्किका इत्युक्ते नैयायिकाः, नैयायिकाणामपि व्यावहारिकदृष्टिरेव अस्ति, सम्प्रदायो नास्ति च आगमसम्प्रदायवर्जितत्वात् इति ब्रूते। लौकिकानां सम्प्रदायो नास्ति, नैयायिकानामपि सम्प्रदायो नास्ति, गुरुमुखात् वेदान्तसम्प्रदायो नास्ति, स्वयं तर्कबलात् उपनिषदं पठित्वा संस्कृतज्ञानबलात्, संस्कृतज्ञानबलात् पठित्वा लौकिक व्यावहारिकदृष्टेः अनुमानप्रमाणबलात् निश्चेतुमिच्छन्ति उपनिषद्मन्त्राणाम् अर्थम्। మరి ఆధునిక అత్రోక్తం శ్రీచరణైరపి లౌకికాः లోకస్య इति లౌకికాः अपि ఆధునికలౌకికాः సంస్కృతం न जानन्ति, तस्य अनुवादम् आङ्ग्लभाषायाम् उपनिषदः पठित्वा तस्य अर्थं कुर्वन्ति, एवमेव भवति। इयमेव सर्वेषां गतिः, सम्प्रदायरहितानां गतिः एवमेव भवति। तत्र अधिकारित्वं कुत्र अस्ति? ते मोक्षम् इच्छन्ति चेत् नैयायिकानां सम्प्रदायो नास्ति, किन्तु अधिकारित्वम् अस्ति। नैयायिकानां सामान्यजनानां भेदः अस्ति। सामान्यजनानां जिज्ञासा नास्ति, मुमुक्षुत्वं नास्ति, वैराग्यं नास्ति। ते वैराग्यपूर्वकं मुमुक्षुत्वपूर्वकं उपनिषदः न पठन्ति लौकिकाः, किन्तु नैयायिकानां वैराग्यमस्ति, मुमुक्षुत्वमस्ति। ते हृदयपूर्वकम् इत्युक्ते परमार्थेन, परमार्थ इति लौकिकार्थः, लौकिकपरमार्थ, परमार्थ इत्युक्ते सिन्सियर्लि इत्यर्थः। परमार्थ इति लौकिकार्थः, लौकिकपरमार्थ, न तु वेदान्तपरमार्थ। परमार्थेन इत्युक्ते सिन्सियर्लि। से परमार्थेन ते मुमुक्षवः विरक्ताः मोक्षमिच्छन्ति, किन्तु शास्त्रवाक्यानि स्वयमेव पठन्ति, प्रत्यक्षेण अनुमानेन वा अथवा मीमांसकापि तथैव कुर्वन्ति। केवलं मीमांसाबलेनैव वाक्यार्थं कर्तुम् इच्छन्ति। अनुमानप्रमेण अर्थापत्तिप्रमाणेन मीमांसाबलेन अध्यारोपपवादरूपप्रक्रियां न अनुसरन्ति। सा प्रक्रिया सम्प्रदायेनैव ज्ञातुं शक्यते। अत एव वेदान्तगुरोः हस्ते एव इयं सम्प्रदायप्रक्रिया वर्तते। केवलं कर्मकाण्डवेदवित्सु अपि इयं प्रक्रिया नास्ति। वेदान्तवित्सु एव वेदान्त अध्यारोपपवादप्रक्रिया अस्ति। अत एव यो वेदान्तप्रक्रियारहिताः अनुमानप्रमाणेन मीमांसाबलेन, मीमांसाबलमित्युक्ते यथा वाक्यार्थनिर्णयकमीमांसाशास्त्रं कर्मकाण्डे अपि प्रयुज्यते। स मीमांसाशास्त्रं कर्मकाण्डस्यापि अस्ति। केवलं मीमांसाबलेन मीमांसकाः वाक्यार्थकाले वाक्यं गृह्णन्ति, वाक्यार्थं गृह्णन्ति, अनुमानमपि कुर्वन्ति। नैयायिकाः अपि अनुमानं कुर्वन्ति, मीमांसासाहाय्येन वाक्यार्थं कुर्वन्ति। उभयमपि तथैव कुर्वन्ति। उभावपि तथैव कुरुतः। मीमांसकानामपि नैयायिकानामपि उभयोरपि सम्प्रदायो नास्ति। सम्प्रदायो नास्ति इत्युक्ते यद्यपि ते मुमुक्षवः विरक्ताः, किन्तु सम्प्रदायगुरुर्न लब्धः। यो अध्यारोपपवादप्रक्रियां जानाति तादृशगुरुसमीपं न गतवन्तः, तादृशगुरुः न लब्धः तैः इति। अयमेव दोषः। इदमत्र स्यात्। सर्वस्य योऽयं मन्ता स मन्तैव साक्षी इति। मन्तैव इत्युक्ते साक्षी एव।
केवलमन्ता साक्षी भवति। केवलमन्ता इत्युक्ते नित्यमन्ता, केवलज्ञाता इत्युक्ते नित्यज्ञाता। नित्यज्ञाता इत्युक्ते को अर्थः? कदाचित् ज्ञेयो न भवति इत्यर्थः। यो ज्ञेयो न भवति केवलज्ञाता इत्युक्ते साक्षिरेव। सी प्रमातृरूपज्ञाता जीवरूपज्ञाता तु अंतःकरण जीवरूपज्ञाता तु प्रत्ययविषयो भवति। जीवरूपज्ञाता प्रत्ययविषयो भवति। अत्र तु मन्तैव इत्युक्ते प्रत्ययविषयो न भवति, ज्ञेयो न भवति। से अत्र द्विविधः ज्ञाता। यो प्रत्ययविषयो भवति ज्ञाता स जीवः, किन्तु यः प्रत्ययविषयो न भवति केवलं ज्ञाता नित्यज्ञाता सदा ज्ञाता स तु साक्षी एव, स तु साक्षी एव भवितुमर्हति। अत एव ज्ञाता ज्ञाता इति यो उच्यते जीवः स तु अध्यारोपित एव। साक्षिणं गृहीत्वा ज्ञेयसम्बन्धेन ज्ञातारं मन्यते। ज्ञेयसम्बन्धम् आपाद्य इत्युक्ते अध्यारोप्य, ज्ञेयसम्बन्धम् अध्यारोप्य ज्ञेयसम्बन्धेन साक्षिणं ज्ञातारं मन्यते। ज्ञातारं मन्यते इत्युक्ते प्रत्ययविषयं मन्यते। तादृशज्ञाता जीव एव भवति। जीव एव भवति कुतः? प्रत्ययविषयः। सः प्रत्ययविषयः। यो प्रत्ययविषयो भवति प्रत्ययरूप एव ज्ञाता। कुतः? अध्यस्तविषय खलु। जीवत्वं तु अध्यस्तमेव। ज्ञेयसम्बन्धम् अध्यारोप्य साक्षिणं ज्ञातारं मन्यते, साक्षिणं जीवं मन्यते। किन्तु जीवो नाम वस्तुतः नास्ति, केवलम् अध्यारोपं विहाय जीवो नाम नास्ति, केवलं चैतन्यमस्ति। जीवस्य वास्तविकस्वरूपं चैतन्यमेव, किन्तु ज्ञेयसम्बन्धं दृष्ट्वा ज्ञातारं द्रष्टारं श्रोतारं जीवं मन्यते। जीवो नाम नास्त्येव तत्र। यं जीवं मन्यते स वस्तुतः चैतन्यमेव। तर्हि जीवः इति न केनचित् प्रमाणेन सिद्ध्यति। एतावत्पर्यन्तं भाष्यकारेण सह चर्चया किं सिद्ध्यति? जीवो नाम नास्त्येव। केन प्रमाणेन सिद्ध्यति ब्रूहि? प्रत्यक्षप्रमाणेन न। प्रत्यक्षप्रमाणेन ज्ञातुर्ज्ञानेन ज्ञेयं ज्ञातुं शक्यते, ज्ञाता ज्ञातुं न शक्यते। अनुमानप्रमाणेनापि ज्ञाता ज्ञातुं न शक्यते। तर्हि केनचिदपि प्रमाणेन ज्ञाता ज्ञातुं न शक्यते, तथापि ज्ञातारं मन्यते। ज्ञातारं प्रत्ययेन जानाति, स केवलम् अध्यारोपः। प्रमाणजन्यो न भवति, तथापि प्रत्ययं करोति चेत् स प्रत्ययः अध्यारोपितकल्पितप्रत्ययः, भ्रान्तिप्रत्ययः। प्रत्यक्षविषयो न भवति, अनुमानविषयो न भवति, तथापि जीवं मन्यते। अहं ज्ञाता, अहं श्रोता, अहं द्रष्टा। अहं श्रोतं ज्ञाता इति श्रोतृत्वं ज्ञातृत्वम् अहंता बुद्धिः कुत्र अस्ति? तत् केवलं कल्पितं, केवलं भ्रान्तिमात्रं। वस्तुतस्तु तत्र साक्षिरेव अस्ति, साक्षी एव अस्ति, साक्ष्येव। साक्षिरेव इति न मन्तव्यं, साक्ष्येव। इदमत्र आकूतम्। इदमत्र हृदयमित्युक्ते द एसेन्स्, तात्पर्यं। सर्वस्य योऽयं मन्ता स मन्तैव इति न स मन्तव्यः स्यात्। न च द्वितीयो मन्तुर्मन्तास्ति। मन्ता यं ज्ञातारं मन्यसे स केवलज्ञाता, जीवरूपज्ञाता न साक्षिरूपज्ञाता। तस्य अन्यो ज्ञाता नास्ति, स एव ज्ञाता। नित्यज्ञाता अन्तिमज्ञाता, तस्यापि ज्ञाता नास्ति। स केवलं ज्ञाता भवति
किन्तु पूर्वपक्षी मन्यते जीवः जीव इत्युक्ते श्रोता मंता विज्ञाता ज्ञातुं शक्यते श्रोता मंता विज्ञाता ज्ञातुं शक्यते श्रोता मंता विज्ञाता नास्ति तत् केवलं कल्पितं श्रोता मंता नास्ति श्रोता मंता प्रत्यय विषय रूपेण नास्ति श्रोतृत्वं प्रत्ययं मन्यसे तद् भ्रांति मात्रं द्रष्टृत्वं प्रत्ययं मन्यसे प्रत्ययमित्युक्ते ज्ञेयं मन्यसे श्रोतृत्वं जानामि द्रष्टृत्वं जानामि ज्ञातृत्वं जानामि यदि मन्यसे स भ्रांति मात्रम् इत्युक्ते कथं केन मात्रं जानासि स भ्रांति प्रत्ययः एव न तु प्रमाणजन्य प्रत्ययः ज्ञेयं पश्यन् ब्रूहि ज्ञाता द्रष्टा श्रोता मंता कथं जानासि ब्रूहि कथं जानासि प्रत्ययेन केन प्रमाणेन नो अहम् अंतःकरणप्रत्ययस्तु ज्ञेयं जानाति ज्ञातारं कथं जानाति सि ज्ञाता ज्ञानसाहाय्येन ज्ञेयमेव जानाति द्रष्टा दर्शनसाहाय्येन दृश्यमेव पश्यति श्रोता श्रवणसाहाय्येन श्राव्यमेव शृणोति मंता मननसाहाय्येन मंतव्यमेव मनुते विज्ञाता विज्ञानसाहाय्येन विज्ञेयमेव विजानाति तर्हि श्रोतारं मंतारं विज्ञातारं कथं जानाति तर्हि श्रोता मंता विज्ञाता यन्मन्यसे तत्तु साक्षिरेव सत् साक्षी एव अयं सिद्धान्तिनाम् अभिप्रायः अतएव ज्ञाता ज्ञाता मन्यसे ज्ञाता नाम नास्त्येव साक्षी तो स्वयं सिद्धः तर्हि आत्मानमहं जानामि अहं जीवोऽस्मि इति जीवोऽस्मि आत्मानं कथं जानासि आत्मा ज्ञातुं न शक्यते यज्जानासि जानामि इति मन्यसे स भ्रान्ति मात्रं जानामि इति केन प्रमाणेन तत्र अंतःकरणप्रत्ययं तु ज्ञेयं जानाति ज्ञातारं कथं जानाति अंतःकरणप्रत्ययं तु श्रवणं तु श्राव्यं जानाति तत्पूर्वमेव उक्तं मया श्रोता केवल श्रोता इव श्रोता श्रोतुं न शक्यते श्रवणेन श्राव्यमेव शृणोति श्रोता यत् शृणोति श्रवणसाहाय्येन श्राव्यं शृणोति द्रष्टा यत् पश्यति दर्शनसाहाय्येन दृश्यमेव पश्यति द्रष्टारं न पश्यति द्रष्टा यत् पश्यति दर्शनसाहाय्येन दृश्यमेव पश्यति दर्शनसाहाय्येन दृश्यं पश्यति द्रष्टा न केनचित् द्रष्टुं शक्यते तथैव ज्ञाता ज्ञानसाहाय्येन ज्ञेयमेव पश्यति ज्ञाता ज्ञानसाहाय्येन ज्ञेयमेव जानाति न तु ज्ञातारं ज्ञानं यद् मन्यसे तत् ज्ञेयस्यैव ज्ञानं ज्ञानं यद् मन्यसे ज्ञेयस्य ज्ञानं न तु ज्ञातुर्ज्ञानम् अतएव ज्ञाता मन्यसे ज्ञाता कुत्र अस्ति ब्रूहि स तु साक्षिरेव ज्ञाता तु साक्षिरेव अहं ज्ञातारं जानामि ज्ञाता कथं ज्ञातुं शक्यते केन ज्ञानेन तु ज्ञेयं ज्ञातुं शक्यते ज्ञानेन ज्ञेयं ज्ञातुं शक्यते ज्ञातारं कथं जानाति अदु अतएव जीवः अस्ति जीवजीवयोर्भेदः अस्ति जीवः ज्ञातुं शक्यते इति मीमांसकाः मन्यन्ते अन्येपि केचन द्वैतिनः विशिष्टाद्वैतिनः जीवः ज्ञायते इति जीवः कथं ज्ञायते सिद्धान्तिनः चर्चायाः प्रारम्भे सिद्धान्तिनः प्रश्नः कृतः तत्र जीवः एव तावत् कथं ज्ञायते इति 63तम भाष्यभागस्य प्रथमवाक्यं तत्र जीवः एव कथं ज्ञायते जीवः केनचित् प्रमाणेन न ज्ञायते तर्हि जीवः न ज्ञायते जीवः नास्ति किं नास्ति यं जीवं मन्यसे स तु चैतन्यमात्रं ब्रह्मैव यं जीवं मन्यसे स चैतन्यमात्रं ब्रह्म जीवो नाम नास्त्येव अहो एतत्तु आश्चर्यकरं सत्यम् आश्चर्यकरमेव
ಆಶ್ಚರ್ಯಕರಂ ಸತ್ಯಂ ಜ್ಞಾತ ಪ್ರಮಾತ ದ್ರಷ್ಟಾ ತು ಬ್ರಹ್ಮೈವ. ಜ್ಞಾನೇನ ಜಾನಾಸಿ ಕಿಂ ಜ್ಞಾತಾರಂ ನ, ದರ್ಶನೇನ ದ್ರಷ್ಟಾರಂ ಪಶ್ಯಸಿ ನ, ದರ್ಶನೇನ ದೃಶ್ಯಮೇವ ಪಶ್ಯಸಿ, ಶ್ರವಣೇನ ಶ್ರಾವ್ಯಮೇವ ಶೃಣೋಸಿ, ಶ್ರೋತವ್ಯಮೇವ ಶೃಣೋಸಿ. ಅತಯೇವ ಸರ್ವಸ್ಯ ಯೋಯಂ ಮಂತ ಸ ಮಂತೈವ ಇತಿ ನ ಸ ಮಂತವ್ಯ ಸ್ಯಾತ್. ನ ಚ ದ್ವಿತೀಯೋ ಮಂತುರ್ಮಂತ ಅಸ್ತಿ, ದ್ವಿತೀಯ ಮಂತ ನಾಸ್ತಿ. ದ್ವಿತೀಯ ಮಂತ ಇತ್ಯುಕ್ತೆ ಮಂತುರ್ಮಂತ ಜ್ಞಾತುರ್ಜ್ಞಾತ, ದ್ವಿತೀಯ ಜ್ಞಾತ ನಾಸ್ತಿ. ದ್ವಿತೀಯ ಜ್ಞಾತ ಯದಿ ಅಸ್ತಿ ದೋಷಕ್ಕಃ ಇತಿ ಕೇವಲಂ ಶುಷ್ಕತರ್ಕಂ ಬ್ರೂತೆ ಆಗಾಮಿ ವಾಕ್ಯಾತ್. ಶುಷ್ಕತರ್ಕಮಿತ್ಯುಕ್ತೆ ಕೇವಲಂ ಅಭ್ಯುಪಗಮ್ಯ ಕೇವಲಂ ತರ್ಕಾಯ, ಕೇವಲಂ ತರ್ಕಾರ್ಥಂ ವಾಚಾ ಅಭ್ಯುಪಗಮ್ಯ ದೋಷಂ ಪ್ರದರ್ಶಯತಿ. ಯದಿ ಸ ಆತ್ಮನೈವ ಮಂತವ್ಯಃ, ಆತ್ಮನೈವ ಮಂತವ್ಯಃ, ಜ್ಞಾತ ಆತ್ಮನೈವ ಜ್ಞಾತ ಜ್ಞಾತ್ರ ಏವ ಜ್ಞಾತವ್ಯಶ್ಚೇತ್, ಜ್ಞಾತ ಟೈಮ್ ಅಭೂತ್, ಜ್ಞಾತ ಜ್ಞಾತ್ರೈವ ಜ್ಞಾತವ್ಯಶ್ಚೇತ್ ಕಿಂ ಭವತಿ ತದಾ ತದಾ येन च मंतव्यः आत्मा आत्मना यश्च मंतव्यः आत्मा तौ द्वौ आत्मानो प्रसज्जेयाताम् इति. सी ज्ञाता ज्ञात्रा एव ज्ञातव्यश्चेत्, ज्ञाता ज्ञात्रा एव ज्ञातव्यश्चेत् तत्र ज्ञाता एव ज्ञाता भवति ज्ञेयमपि भवति, एक एव आत्मा ज्ञाता अपि भवति ज्ञेयमेव भवति, एक एव आत्मा द्वौ आत्मानो भवति किम् इति केवलम् अभ्युपगम्य तर्कदोषं, तर्केण अभ्युपगम्य तत्र दोषं प्रदर्शयति. समयो जातः, श्वो वक्षामः. आयतल्ल टैम् आयता आयतु. ओम शांति शांति शांति. हरि ओम श्री गुरुभ्यो नमः. हरि ओम तत्सत्.